जानकीकान्तस्मरणं जय जय राम राम। सप्तपञ्चाशः सर्गः। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं शिष्यश्रवणकादम्बम् अभ्रशैवालशाद्वलं श्रीहरये नमः। सचन्द्रकुमुदं रम्यं सार्ककारण्डवं शुभं शिष्यश्रवणकादम्बम् अभ्रशैवालशाद्वलं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंसविलोलितं वातसङ्घातजातोर्मि चन्द्रांशुशिशिराम्बुमत् भुजङ्गयक्षगन्धर्व प्रबुद्धकमलोत्पलं हनुमान् मारुतगतिः महाणूरिव सागरम् अपारमपरिश्रान्तः पुप्लुवेगगणार्णवं ग्रसमान इवागाशं ताराधिपमिवोल्लिखन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलं मारुतस्यात्मज श्रीमान् कपिः व्योमचरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च हरितारुणवर्णानि महाभ्राणि च काशिरे प्रविजन्नभ्रजालानि निष्क्रामंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधाभ्रगणापन्नगोचरः धवलाम्बरः दृश्यादृश्यतनुर्वीरः तदा चन्द्रायतेऽम्बरे तार्क्ष्यमाणो गगने बभासे वायुनन्दनः दारयन्नि मेघवृन्दानि निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा बलं घोरं वैदेहीमभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च समुपस्पृश्य वीर्यवान् ज्यामुक्तैव नाराजः महामेघोऽभ्युपागतः स किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननाद हरिपुङ्गवः सपूरयामास कपिः दिशो दश समन्ततः नदन्नादेन महता मेघस्वनमहास्वनः सतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूलः लाङ्गूलं चाप्यकम्पयत् तस्य नानद्यमानस्य सुपर्णाचरिते पथि फलतीवास्य घोषेण गगनं सार्कमण्डलम् एतु तत्रोत्तरे तीरे समुद्रस्य महाबलाः पूर्वं संविष्टिताः शूराः वायुपुत्रदिदृक्षवः महतो वायुनुन्नस्य तोयदस्येव गर्जितं शुश्रुवुस्ते तदा घोषं ऊर्वेगं हनूमतः ते दीनवदनाः सर्वे शुश्रुवुः काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्यनिनदोपमं निशम्य नदतो नादं वानरास्ते समन्ततः बभूवुः उत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवांस्तु हरिश्रेष्ठः प्रीतिसंहृष्टमानसः उपामन्त्र्य हरीन् सर्वान् इदं वचनमब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान्नात्र संशयः न ह्यस्य कृतकार्यस्य नादयेवं विदो भवेत् तस्य बाहुर्वेगञ्च निनादञ्च महात्मनः निशम्य हरयो घृष्टाः समुत्पेतुः ततस्ततः तेन गाग्राण्यगाग्राणि शिखरात् शिखराणि च प्रकृष्टाः समपद्यन्त हनुमन्तं दिदृक्षवः ते प्रीताः पादपाग्रेषु
गृह्यशाखाः सुपुष्पिताः वासांसीव प्रशाखाश्च समाविद्यन्तवानराः गिरिगह्वरसंलीनः यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमाने मारुतात्मजः तमभ्रगणसङ्काशम् आपतन्तं महाकविं दृष्ट्वा देवानराः सर्वे तस्तुः प्राञ्जलयस्तदा ततस्तु वेगवान् तस्य गिरेर्गिरिनिभक्कविः निपपातमहेन्द्रस्य शिखरे पादपाकुले हर्षेण पूर्यमाणासौ रम्ये पर्वतर्झरे छिन्नपक्षैवाकाशात् पपादधरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनूमन्तं महात्मानं परिवार्योपदस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे तमारोगमुपागतम् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुतात्मजं हनूमांस्तु गुरून् वृद्धान् जाम्बवत्प्रमुखांस्तदा कुमारमङ्गदं चैव सोवन्दतमहाकविः सताभ्यां पूजितः पूज्यः कपिभिश्च प्रसादितः दृष्टासीतेति विक्रान्तः संक्षेपेण न्यवेदयत् विषसाद च हस्तेन गृहीत्वा बालिनः सुतं रमणीये वनोद्देशे महेन्द्रस्य गिरेस्तदा हनुमानब्रवीत् धृष्टः तदा तान् वानरर्षभान् अशोकमणिका संस्था दृष्टा सा जनकात्मजा रक्ष्यमाणा सुघोराभिराक्षसीभिः अनिन्दिता एकवेणीधरा दीना रामदर्शनलालसा उपवासपरिश्रान्ता जटिला मलिना कृशा ततो दृष्टेति वचनं महार्थममृतोपमं निशम्य मारुते सर्वे मुदिता वानरा भवन् क्ष्वेलन्त्यन्ये नदन्त्यन्ये गर्जन्त्यन्ये महाबलाः चक्रुः गिलिगिला मन्ये प्रतिगर्जन्ति चापरे केचित् उच्छ्रितलाङ्गूलाः प्रहृष्टाः कपिकुञ्जराः अञ्चिताय दीर्घाणि लाङ्गूलानि प्रविव्यथुः अपरे च हनूमन्तं वानराः वारणोपमम् आप्लुत्य गिरिशृङ्गेभ्यः संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनूमन्तम् अङ्गदस्तमथाब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचमनुत्तमां सत्त्वे वीर्येण ते कश्चित् समो वानर विद्यते यदवप्लुत्य विस्तीर्णं सागरं पुनरागतः जीवितस्य प्रदातानः त्वमेको वानरोत्तमा त्वत्प्रसादात् समेष्यामः सिद्धार्था राघवेण तु अहो स्वामिनि ते भक्तिः अहो वीर्यमहो धृतिः दिष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दिष्ट्या त्यक्षति काकुत्स्थः शोकं सीतावियोगजं ततोऽङ्गदं हनूमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिताः भेजिरे विपुलाः शिलाः श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चाभिलङ्कायाः सीताया रावणस्य च तस्तुः प्राञ्जलयः सर्वे अनुमद्वदनोन्मुखाः तस्थौ तत्राङ्गदः श्रीमान् वानरैः बहुभिर्वृतः उपास्यमानो विबुधैः दिवि देवपतिर्यथा हनूमता कीर्तिमता यशस्विना तथाङ्गदेनाङ्गदबद्धबाहुना मुदा तदध्यासितमुन्नतं महत् महीधराग्रं ज्वलितं श्रियाभवत् श्रीहरये नमः। हनूमता कीर्तिमता यशस्विना तथाङ्गदेनाङ्गदबद्धबाहुना मुदा तदध्यासितमुन्नतं महत्
महीधराग्रं ज्वलितं श्रियाभवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे श्री हनुमत्प्रत्यागमनं नाम सप्तपञ्चाशः सर्गः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम, जय आञ्जनेयस्वामिनः, जय